वेदते कुजन्मयः अग्निर्देवः मानवः सूर्यचक्षुषु विष्णो देव अवतागमन्ये भद्रं कर्णेभिः शृणुयां देव भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवागुं ससानुभिर्यजेमहे देवहितं जदायुः सतमिन्नु शरदो अन्तिदेवाचत्रा न चक्राचरतं तनुन्नाम्मा पुत्रासु यत्र पितरो भवन्ति मानो मच्छारीरिकतायुर्गन्तोः आदितिर्गौरादितिरन्तरिक्षिमादितिर्माता सा पिता सा पुत्र विश्वे देवादितिः पञ्चजना अदितिजातमदितिजनेकं द्योहौ ओम शांतिरंतरिक्ष भूम शांतिः पृथ्वी शांतिरापः शांतिरुभयः शांतिः विश्वे देवाः शांतिः वनस्पतयः शांतिर्विश्वे देवाः शांतिर्ब्रह्मा शांतिः सर्वभूम शांतिः शांतिरेव शांतिः सामा शांतिर्यतो यतः समेहते ततो नो अभयं कुरु सन्ना कुरु प्रजाभ्यो अभयं नापशुभ्यः सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः।